అదే వాళ్ళు ఫోన్ చేయమంటే నంబర్ లేదట. చేయి మీరు బయటకు మళ్ళీ మీరు ఏరి మధ్యలో నాకు शिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् अथ श्रीपुष्पसङ्काशं हारनूपुरशोभितं रत्नकङ्कणकेयूरं कृष्णं वन्दे जगद्गुरुं गुरुलालकसंयुक्तं पूर्णचन्द्रनिवारणं विलसत्कुण्डलधरं कृष्णं वन्दे जगद्गुरुं मन्दारगन्धसंयुक्तं चारुहासं चतुर्भुजं वैरिपिञ्चावचूडाकं कृष्णं वन्दे जगद्गुरुं पद्मपत्राक्षं नीलतीमूतसन्निभं यादवानां शिरोरत्नं कृष्णं वन्दे जगद्गुरुं रुक्मिणीकेलिसंयुक्तं पीताम्बरसुशोभितम् अवाप्ततुलसीगन्धं कृष्णं वन्दे जगद्गुरुं गोपिकानां कुजद्वन्द्वा कुङ्कुमाङ्कितवक्षसं श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरुं श्रीवत्साङ्गं महोरस्कं वनमाला विराजितं शङ्खचक्रधरं देवं कृष्णं वन्दे जगद्गुरुं कृष्णाष्टकमिदं पुण्यं प्रातरुत्थाय यः पठेत् कोटिजन्मकृतं पापं स्मरणेन विनश्यति ॐ माताय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवती अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणि नमोऽस्तु ते व्यासविशालबुद्धे तुलारविन्दायतपत्रनेत्र येन त्वया भारततैल
दुष्टते दुर्जेकितानः काशीराजस्य वीर्यवान् युधामन्युश्च विक्रान्ता उत्तमौजाश्च वीर्यवान् अस्माकं तु विशिष्टा एतानि होतशिरोत्तमः भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अन्ये च बहवः शूरा मदत्ते त्यक्तजीविताः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तु सर्व एव हि तस्य सञ्जनयन् कर्षन् गुरुवृत्तपितामहः श्रीमन्नाथं विहत्योषयिषन्तं धर्मो प्रतापवान् ततश्चैकाच्यभेद्यश्च भगवान् करोमुखः सहसैवाभ्यहन्यन्त शशस्त्रकुतुलो भवतु ततस्येतैरहयैर्युक्ते महतिष्यन्तरे स्थितौ पाण्डवश्चैव दिव्यौ षट्कौ परदत्मतो पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौर्णं दत्मो महाशङ्कं भीमकर्मवृषोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः काश्यश्च परमेश्वरः शिखण्डी च महारथः दुष्टधूमो विराटश्च सात्यकिश्च बलान्वितः द्रुपदो द्रौपदेया च सर्वशः पृथिवीपते सौभद्रश्च महाबाहो शङ्कादत्मौ कृतकृतः सघोषो दातराष्ट्राः हृदयानि व्यतारयत् ज्ञानस्य पृथिवीञ्चैव कुमुरो यरुणादयत् अतव्यवस्थितान् दृष्ट्वा दातराष्ट्रान् कवित्रयः कौरवे शस्त्रसम्पाते तनुरुद्यम्य पाण्डवा ऋषिकेशं तथा वाक्यं हितमाहमहीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युतः यावदेका निरीक्षेऽहं योद्धुकामानसुस्मिताः कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे यस्य मानानवेक्षेऽहं ययेतुरससमागताः धातराष्ट्रस्य दुर्बुद्धे युद्धे क्रियति केशवः सञ्जय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारतः सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणपनुततः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतान् समवेतान् कुरूनिति तत्रापश्य स्थितान् पार्था पितॄनपितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखीस्तथा स्वसुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धून् कृपया परयाविष्टो विषीदन्तिदमब्रवीत् अर्जुन उवाच दृष्ट्वेवं स्वजनं कृष्णायुयुत्सुं समुपस्थितं श्रीदन्ति मम गात्राणि मुखं च परिशुष्यति देवदुष्टशरीरे मे रोमहर्षश्च जायते गाण्डीवं संसदे हस्तात् तच्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोऽनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन येषामर्थे काङ्क्षितं नो राज्यं भोगा सुखानि च तैरेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्य पितरा पुत्रास्तथैव च पितामहः मातुला स्वतुला पौत्राश्चाला सम्बन्धिनस्तथा एतान् हन्तुमिच्छामि भगतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किं नु महीकृते निहत्य दान्तराष्ट्रान् कापि
महत्वा सुखिनः श्याम माधव यद्यपेते न पश्यन्ति लोको मानसेतसः कुलक्षय कृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः आपादस्माभिवर्तितुम् कुलक्षय कृतं दोषं प्रपश्यद्विर्जनार्दनः कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनः कर्मे नष्टे कुलं कृष्णम् अधर्मो विभवत्युतः अधर्मापि भवन् कृष्णा प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वाचेया जायते वर्णसङ्करः संकरो नरकायैव कुलज्ञानं कुलस्य च अदन्ति पितरो येषां लुप्तपिण्डोदकक्रियः दोषैरेतैः कुलज्ञानं वर्णसंकरकार्यैः दुःसाध्यन्ते जातिधर्मः कुलधर्मा च साक्षताम् कुलधर्माणां मनुष्याणां जनार्दना नरके नियतं वासो भवति जनुसुश्रुमः अहोपतमहत्पापं कर्तुं व्यवसितायं यद्राजसुतलोभेन हन्तुं स्वजनमुद्यता यदि मामप्रतीकारं अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रानले अन्युत्कन्ने चेमतरं मदे सञ्जय उवाच एवमुक्त्वार्जुनः सङ्केरतोपस्थौ पाविशत् विसृज्य जलं शापं शोकसंविघ्नमानसः ॐ तत्सत् श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः अहं सर्वपादेभ्यो मोक्षयिष्यामि मा शुचः। ॐ श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः साङ्ख्ययोगः सञ्जय उवाच तं तदा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् इतीदं तमिदं वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वाकस्थलमिदं विशने समुपस्थितम् अनादिदुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुना दैव्यमास्मकमहपात्ता नैतत्त्वयुपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठपरन्तप अर्जुन उवाच कथं भीष्ममां साङ्ख्ये द्रोणं च मधुसूदन इषु विप्रतियोज्यामि पूजार्हमरिसूदन गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं वक्ष्यमपीरयते हत्वार्थकामां सुगुरूनिहैव पुञ्जीय भोगान् कुटिलप्रदिग्धान् न चैतद्विद्मकरदन्नो गरीयो यद्वादयेर्मयदि वानो जयेयुः यानेव हत्वा न विधिविषामः देवस्थिताः प्रमुखेदातराक्षाः आत्मन्यदोषोपहतः स्वभावः पृच्छामि त्वामधर्मसम्मूढचरितः यत्श्रेयश्चान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं चाजिमां त्वां प्रपन्नम् न हि प्रपश्यामि महापनुज यच्छोषणमिन्द्रियाणाम् आवाप्य भूमावस्वर्गमृद्धं राज्यं सुराणामधिकाधिपत्यम् सञ्जय उवाच एवमुक्त्वा उचीकेशं पुराकेशपर्णवः अयोध्य इति गोविन्दं कृत्वा दृष्टिं बभूवः तमुवाच ऋषिकेशः परसन्निव भारतः सेनयोरुभयोर्मध्ये श्रीगन्धमिदं वचः श्रीभगवानुवाच असोस्यानन्दशोचस्त्वं प्रज्ञावादां च वाससे तथासूनतथासूञ्चानानुशोचन्ति पण्डिताः अद्येवाहं यातुनासं न त्वं निर्णयनादिवाः न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यदा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यते मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदा आगमापायिनो नित्यातां स्थितिश्च भारतः यन्ते ते पुरुषं पुरुषर्षभा सुखं धीरं सोमृतत्वाय कल्पते नासतो विद्यते भावो नाभावो विद्यते सदा
शोचितुमर्हति अनाशिनो प्रमेयश्च तस्मादुद्यस्त भारत उभौ तौ न विजानीतो नायं हन्ति न हन्यते अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे कथं स पुरुषः पार्था तं घातयति हन्तिकम् तथा शरीराणि विहाय दीनान्यानि संजाति नवानि देहि नैनं चिन्तन्ति शस्त्राणि नैनं तः विपावकः अजैनं वेदयन्त्यापो न शोचयति मारुतः अच्छेद्यो यमराज्योऽयं संक्लेशो शोचयेव च नित्यः सर्वजगत्स्थाणो अचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयं अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे कृतं तथा वित्तं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येते नत्वं शोचितुमर्हसि अव्यक्तानि भूतानि व्यक्तमद्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवनः आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वा केनं वेद न चैव कश्चित् नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि कर्मातियुद्धश्रेयो न्यक्षत्रियस्य न विद्यते यदृच्छया सोपानं स्वगत्पालमवावृतम् सुखिनः क्षत्रिया पार्था लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमं धर्मं संग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं च विभूतानि कथयिष्यन्ति ते व्ययाम् तन्भावितस्य च कीर्तिर्मरणादतिरिच्यते भयप्रदानमन्यन्ते त्वां भारत येषां च त्वं बहुमतो भूत्वा यास्यति राघवम् आवाक्यवादां च बहून् वदिष्यन्ति तवाहिताः निन्दं सत्तव सामर्थ्यं ततो दुःखतरं गतिम् अतो वा प्राप्स्यसे स्वर्गं चित्वा वा भोक्ष्यसे मयि तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यति येषाके विद्यासाके बुद्धिर्योगे कृपां कुरु पुष्यायुक्तो यया पार्था कर्मबन्धं प्रहास्यति देहाभिज्ञानाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन बहुशाखाजनान्तश्च बुद्धयो व्यवसायिनां ज्ञानिनां पुष्पितां वाचं प्रवदन्त्य विपक्षितः वेदवादरतः पार्था नान्यदस्तीति वादिनः कामात्मनः सत्त्वपरा जन्मकर्मफलप्रदा क्रिया विशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां दया बृहत्सरेषां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्यविषया वेदा निष्त्रैगुण्यो भवार्जुन निद्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानन्तपुरपाले सर्वथा संवृतोदये तावान् सर्वेषु वेदेषु ब्राह्मणस्य विधानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भो मा ते सङ्कोऽस्तकर्मणि योगस्थं कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्योतमो भूत्वा समत्वं योग उच्यते दूरेण शरणं कर्म
बुद्धौ शरणमन्विष्यातुपनाफलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्मात् योगाय युज्यस्व योगकर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ता पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतं यस्य श्रुतस्य च श्रुतियुक्तैवन्नादे यदा स्थास्यति समादावचला बुद्धिः तथा योगमवाप्यते अर्जुन उवाच स्थितप्रज्ञस्य का वाचा समाधिस्तस्य केशव स्थितधीतिं प्रभासे यत्क्रोधः स्थिततिर्मुनिरुच्यते सर्वत्राणविस्नेहा तत्तत्प्राप्तिर्वासुवः नादिनन्दति समानते चाय पूर्वं रसवर्षं रसोपेत्य इन्द्रियाणि समाधीनि नरन्ति प्रत्येन्द्रियाणि संगात् सञ्जायते निर्विधेयात्मा प्रसादमधिगच्छति अवयतश्चान्ते अशान्तस्य कुतः सुखम् तदस्य हरति प्रज्ञां वायुर्नमामि वामति प्रतिष्ठिता यस्यां जाग्रति भूतानि तानि च पश्यतो मुनिः सर्वे सचान्यमाप्नोति न कामकामी निर्ममो निरहङ्कारः सचान्यगीता अतत्त्वयोऽध्यायः कामयानः ज्ञानयोगेन संज्ञानं कर्मयोगेन योगिनां न कर्मणा मनारम्भा नैष्कर्म्यं पुरुषोऽप्सुते सिद्धिं समधिगच्छति नहि कश्चिच्चनमपि जातुतिष्ठत्य कर्मसु कार्यते न जः कर्म सर्वप्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य ते मनसा स्मरन् इंद्रियार्थात्मा विद्याचारस्य भगवते सुनः कर्मेन्द्रियैः कर्मयोगम् असक्तस्य विशिष्यते नियतं कुरु कर्म स्वं कर्म जातो यकर्मणः शरीरयात्रापिडकेन प्रसिद्ध्येन कर्मणः यज्ञातात्मनो एव च कर्मणि यदि जगं न वर्तेयं जातु कर्मण्यतन्त्रितः आत्मानुवर्तन्ते मनुष्या पार्थ सर्वशः बुद्धिते युवे लोकान् कुर्यां कर्म सेवम् संकरस्य च कर्तस्य उपज्ञानिनां प्रजा कर्ता कर्मण्य विद्वांसो यथा कुर्वन्ति भारत विद्वांसदा सक्तास्ति लोकसङ्ग्रहम् न बुद्धिभेदं जनयेत् अज्ञानं कर्मसङ्गिनां जोषये सर्वकर्माणि विद्यायुक्तसमाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारमूढात्मा कर्तारमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणागुणेषु अकर्ता इति मत्वा न सज्जते प्रकृते गुणसम्मूढा सज्जन्ते गुणकर्मसु आह कृष्णविदो मन्दान् कृष्णविद् न विचारये मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसाम् निरासेनेर्ममो भूत्वा बुद्ध्यस्व विगतज्वरः एवेव तदिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धाभक्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः एते तदप्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढां स्वां वृत्तिरष्टानचेतसः सदृशं चेतसे स्वस्या प्रकृते ज्ञानवानरे प्रकृतिं यान्ति भूतानि निग्रहं किं करिष्यति इन्द्रियस्येन्द्रियस्यातेनादतेषौ व्यवस्थितौ तयोर्नाशमागस्य त्रयस्य परिपथः
श्रेयान् स्वधर्मो विगुणः परधर्मात्मनुस्थितः अर्जुन उवाच अनित्यं रजवार्थेया फलादिवनियोजितः कामये च क्रोधये च रजो गुणसमुद्भवः तु मे नाम्रियते वैर्यथा तर्षो मलेरजः आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणम् इन्द्रियाणि मनो बुद्धिः अस्याधिष्ठानमुच्यते श्रीकृष्णार्जुनसंवादे तृतीयोऽध्यायः अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीता ज्ञानकर्मसंन्यासयोगः श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवान् तदनेतद्विजानीयां त्वमादौ प्रोक्तवानिति श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन अजोऽपि सन्नं व्ययात्मा भूतानामीश्वरोऽपि सन् यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अन्यन्तः कर्मणां सिद्धिं यजन्त इह देवताः मुमुक्षवे कर्मेति तवयोग्यस्तमोहिताः कर्मणो च विभोक्तव्यं भोक्तव्यं च विकर्मणः मुक्तो निराश्रयः निराशीर्यत चित्तात्मा त्यक्त सर्वपरिग्रहः यदृच्छारामसन्तुष्टो द्वन्द्वातीतो विमत्सरः गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः ब्रह्मार्पणं ब्रह्म ब्रह्मयज्ञः तपोयज्ञः योगयज्ञः सदा परे अपाने दुवदि प्राणं प्राणे पानं तदा परे अपरे नियताहारः प्राणान् प्राणेषु दुह्वति यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनम् एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे श्रेयान् द्रव्यमयाद्यज्ञा ज्ञानयज्ञः परन्तपः तद्विद्धि प्रणिपातेन परिप्रस्थेन सेवयः यज्ञात्वा न पुनर्मोहं एवं यास्यति पाण्डवः अपि चेदपि पापेभ्यः सर्वेभ्यः पापकृत्तमः
एतैषां चितमित्तोऽग्निर्भस्मसात् कुरुतेऽर्जुनः ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तदा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते स्वयं योगसंसिद्धः कालेन न विद्यते यत्तावान् भवते ज्ञानं तत्परस्तं यतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिं अग्रेणाभिगच्छति अज्ञत्ता चक्रगानश्चा संशयात्मा विनश्यति कायं लोकोऽस्ति न परां सुखं संशयात्मनः योगसंन्यस्य कर्माणां ज्ञानसंचिन्न संशयम् आत्मवर्थं न कर्माणि विबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतं दुःखं ज्ञानाचिनात्मनः चित्तैनं संशयं योगम् आदितोऽस्ति भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः ॐ श्रीकृष्णपरब्रह्मणे नमः श्रीमद्भगवद्गीता पञ्चमोऽध्यायः कर्मसन्न्यासयोगः अर्जुन उवाच सन्न्यासं कर्मणां कृष्णा पुनर्योगं च संसति यस्येयतयोरेकं तन्मे ब्रूहि सुनिश्चितम् श्रीभगवानुवाच ज्ञानकर्मयोगस्य श्रेयसकरावो तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते ज्ञेयस्य नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति तीर्थन्तो हि महाभागो सुखं पन्थात्मुच्यते साङ्ख्ययोगौ पृथक्काला प्रवदन्ति न पण्डिताः एकमप्यास्ति सम्यक् उभयोर्विन्दते फलम् यस्साङ्ख्यै प्राप्यते स्थानं तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति सन्न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्माणचिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विदितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्फलितो पश्यन् शृण्वन् स्पृशन् जिघ्रन् नश्यन् गच्छन् स्वपन्तसन् परमस्युसृजन् गृह्णन् विमृशन् विमृशन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति कारयन् ब्रह्मण्यादाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यतेन स पापेन पद्मपत्रमिवाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वा प्रशुद्धये युक्तकर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि सुप्रवर्तते नादस्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तद्विज्ञानं येषां नाशितमात्मनः तेषामादित्यवत् ज्ञानं प्रकाशयति तत्परम् तद्बुद्धया तदात्मानं तन्निष्ठा सत्परायणा गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः विद्याविनयसम्पन्ने ब्राह्मणे जगत्सिने सुनिचैव सभाकेता पण्डिता समदर्शनः इहैव त्रैकितः सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थितः अप्रदुष्टेन्द्रियं प्राप्य नोति चेत्प्यजराप्रियम् स्थिरबुद्धिरसम्मूढो ब्रह्मविद् ब्राह्मणि स्थितः बाल्यस्पर्शेषु सक्तात्मा विद्यात्मनि यस्सुतम् तब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते एहि संस्पर्शजा भोगा दुःखयोनयेते आद्यन्तवन्तः कौन्तेया न तेषु रमते पुरः शक्नोति दैवयः सोढुम् प्राक्शरीरविमोचनः कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः योऽत्र सुखोत्तरारामः स
आत्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्वस्यां कृत्वा बहिर्वार्यं चक्षुश्चैवान्तरे भ्रुवो प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धिर्निर्मोक्षपरायणः विगतेच्छाभयक्रोधो यस्तदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरम् सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः ॐ श्रीकृष्णपरब्रह्मणे नमः श्रीमद्भगवद्गीता अथ षष्ठोऽध्यायः आत्मसंयमयोगः श्रीभगवानुवाच अनाश्रितकर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निं न चाप्रियः यं सन्न्यासमिति योगं तं विद्धि पाण्डव न हि असंन्यस्य सङ्कल्पो योगी भवति कश्चन आरुरुक्षोर्नियोगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते यदा निर्ययातेषु न कर्म संसज्जते सर्वसङ्गमसंन्यासी योगारूढस्तदोच्यते उत्तरेणात्मनात्मानं आत्मानमवसादयेत् आत्मैव चात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मनः जितः अनात्मनस्तु शत्रुस्ते वर्तेतात्मैव शत्रुवत् जितात्मना प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानावमानयो ज्ञानविज्ञानतृप्तात्मा कूटस्थो जितेन्द्रियः युक्तयुक्तुच्यते योगी समलोष्टात्मकाञ्चनः सुहृद्मित्रावदासीना मध्यस्थद्वेषवन्तुषु साधुस्तपितपापेषु समबुद्धिर्विशिष्यते योगी युक्तेन सततम् आत्मानं वसिष्ठः एकाकी यतचित्तात्मा निराशीलपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युत्थितं नातिनीतं जयिताचिन कृतोत्तरम् तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्जात् योगमात्मनि शुद्धये समयोगी नियतमानसः शान्तिं निर्वाणपरमं मत्सं सामधिगच्छति नात्यस्तसुयोगस्ते नैकान्तमनस्करः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुनः युक्ताहारयुक्तस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते सिद्धः सर्वकामेभ्यो युक्तयुच्यते तरः यदा दीपो निवातस्थो नेत्रते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं सत्यं नात्मनि दुष्यति सुखमत्यन्तिकं यत्तत् बुद्धिग्राह्यमतीन्द्रियम् वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यते नाधितो निश्चरति मनश्चञ्चलमस्थिरम् ततस्ततो नियम्य तत् आत्मन्येव वशं नयेत् प्रशान्तमनसंज्ञेनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषम् युध्यन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्मसंस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतसमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स जनेन प्रणश्यति सर्वभूतस्थितं यो मां
सर्वदा वर्तमानोऽपि तयोगीमयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति अर्जुन सुखं वा यदि वा दुःखं स योगी परमो मदः अर्जुन उवाच योऽयं योगस्तया प्रोक्ता साम्येन मधुसूदनः एतस्याहं न पश्यामि चलत्वात् निकृतिना चञ्चलं हिमनः कृष्ण प्रमादि बलवदृढम् तस्याहं निग्रहं मन्ये वायोरिव सुदुस्तरम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेतु न कौन्तेय वैराग्येन च गृह्यते असंशयात्मना योगो दुष्प्राप इति मे मतिः पश्चात्मना तु यतता चित्तो वाप्तुमुपायतः अर्जुन उवाच अयति श्रद्धयोपेतो योगाच्चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं सुलभते कच्चिन्नोपयविप्रस्ता चिन्ना प्रविवनश्यते अप्रदिशो महाबाहो विमूढो ब्रह्मणस्पति एतन्मे संशयं कृष्णा चेत्तुमर्हस्य चेतसः वदस्य संशयस्यास्याच्चित्तानुपपद्यते श्रीभगवानुवाच आत्मनैवेह नामुद्रा विनाशस्य विद्यते न हि कल्याणकृत् कच्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समः शुचीनां श्रीमतां गेहे योगभ्रष्टोऽभिजायते अथवा योगिनामेवाग्रे भवति एतत्ति दुर्लभतरं लोके जन्म यदीदृशम् तत्ततं बुद्धिसंयोगं लभते पौर्वदैविकम् यतते च ततो भूयः संसिद्धौ कुरु नन्दनः पूर्वाभ्यासेन तेनैव ह्रियते ह्यवचोपितः जिज्ञासुरपि योगश्चात्यप्त ब्रह्मादि वर्तते प्रयत्नान्यतमानस्तु योगी संशुद्धनिर्विशः अनेकजन्म संसिद्धः ततो याति परां गतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मेभ्यश्चाधिको योगी तस्मात् योगी भवार्जुनः योगिनामपि सर्वेषां मद्गतेनान्तरात्मनः श्रद्धावान् भजते यो मां समे युक्ततमो मदः योगिनामपि सर्वेषां मद्गतेनान्तरात्मनः श्रद्धावान् भजते यो मां समे युक्ततमो मदः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वभावेभ्यो मोक्षयिष्यामि मा शुचः ॐ श्रीकृष्णपरब्रह्मणे नमः श्रीमद्भगवद्गीता अथ सप्तमोऽध्यायः ज्ञानविज्ञानयोगः श्रीभगवानुवाच मय्यासक्तमनः पार्था योगं युञ्जन्मदाश्रयः अथं जयं समग्रं मां यथा ज्ञास्यसि तच्छृणु ॐ श्रीकृष्णपरब्रह्मणे नमः श्रीमद्भगवद्गीता भवति ये प्रभो श्रीविष्णुवाच प्रारब्धं भुज्यमानोऽपि गीताभ्यासरतस्ततः समुद्रस्य सुखीयोगे कर्मणा मोहलिप्यते महापापादिपापानि गीताध्यानं करोति चेत् क्वचिस्पर्शनं कुर्वन्ति नयने जलमन्दसा गीताया पुस्तकं यत्र यत्र पाठप्रवर्तते तत्र सर्वाणि तीर्थानि प्रयागादीनि तत्र वै सर्वे देवाच ऋषयो योगिनः पन्नगाच्चये गोपाला गोपिका पापी नारदोत्सवपाश्रयै सहायो जायते शीघ्रं यत्र गीता प्रवर्तते यत्र गीता विचारस्य पठनं पाठनं श्रुतं तत्राहं निश्चितं पृथ्वी व्रतामि सदैव हि गीताश्रयोऽहं तिष्ठामि गीतामे योगमं कुर्वन् गीताज्ञानमुपाश्रित्य त्रीन् लोकान् पालयाम्यहम् गीता मे परमा विद्या ब्रह्मरूपा
हस्ताभ्यामभयप्रदां मणिगणैः प्राणाविदैः पूजितां पार्श्वे पङ्कजचन्द्रपद्मनिर्युक्तां सदा चैत्यभिः भगवती हरिवल्लभे मनोज्ञे त्रिभुवनपूजितरिप्रसीदमह्यं श्रेष्ठां विभूतिं सुरभिं नमामि परमात्मिकाम् कन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीं नमामि कमलां कान्तां क्षमां क्षीरोदसङ्गवाम् अशोकामृतां दीप्तां लोकशोकविनाशनीं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं अहलादजननीं पुष्टिं शिवां शिवकरीं सतीं प्रीतिपुष्करणीं शान्तां सुप्तमाल्यां वरां प्रियां वसुन्धराम् उदाराङ्गां हरिणीं हेममालिनीं नृपवेत्नगतानन्दां वरलक्ष्मीं वसुप्रदां नमामि मङ्गलां देवीं विष्णुभक्तस्थलस्थितां दारिद्र्यदंसिनीं देवीं सर्वोपद्रववारिणीं त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं दासीभूतसमस्तदेववनितां श्रीविष्णुहृत्कमलवासिनि विश्वमातः लक्ष्मी प्रसीद सततं नमतां शरण्ये दारिद्र्यदंशनं कृत्वा सर्वमाप्नोति यत्नतः येन श्रियमवाप्नोति कोटिजन्मदरिद्रतः अष्टैश्वर्यमवाप्नोति कुबेरैव भूतले येन श्रियमवाप्नोति कोटिजन्मदरिद्रतः प्रातःकाले पठे नित्यं सर्वदुःखोपशान्तये श्रीलक्ष्मी अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिविज्ञानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् विश्वं विष्णुर्वषट्कारो भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी चैतन्योऽक्षर एव च योगो योगविदां वेद प्रधानपुरुषः